चित्सभानायकं वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाभ कुचाश्लिष्टकळेबरम् विराट्हृदयपद्मस्थ त्रिकोणे शिवया सह सयो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह सयो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। शिवकामी कुचाम्भोज सव्यभागपरिष्कृतः सयो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। करस्थडमरुद्ध्वान परिष्कृतरवागमः सयो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु।